कस्त्वम्? उग्रभैरवः। किमपेक्षितम्? आघोषितं किल त्वया अहं ब्रह्मास्मि इति अतो मन्ये न ते देहे मोहः न किम्? नास्ति। ततः किम्? अस्ति कश्चित् फललाभस्तव देहेन मे तथासि किम्? किं प्रयोजनम्? उपहरिष्यामि कायमिमं कालिकायै बलिम् उपकृत्य च जेष्यामि मोक्षपदवीम् यद्यस्ति तित्स एहि मया सह। याचितं मे शरीरम् अर्पितं मे शरीरम्। जपोजल्पः शिल्पं सकलमपि मुद्राविरचनगतिः प्रदक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखम् अखिलमात्मार्पणदशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम्। दृष्टं वा सुरेश्वर आचार्यपादो यदस्मासु पिदधाति। स्वास्ति नास्ता नापि विश्रान्ति सदा शास्त्रविमर्शः ग्रन्थप्रणयनञ्च निरन्तरं यात्रा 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 तन्नाश्चर्यं यद्देश व्याधिः
असकृदनीय प्रार्थये विश्रम्यतामिति न संशृणुते अस्माभिरेव वादः क्रियते विद्वन् मण्डलीषु इति न्यवेदयम् करिष्यथैव परस्तादित्याः किं करणीयम् न किंचित तं बाधते यदि किंचित यत्किंचिदेतत् अबेहि किं मा चक्षुषा क्षिपन्निव सरोदोपहसति विचित्रमेतत् यशरीरक्षपणे कृतप्रतीक्षा कृतान्ता स एव तद्भरणे कृतक्षणेति तेन हसामि माथे भूत देहे ममता न तव कृते ध्रियस्य लोकस्य कृते अस्ति महत् प्रयोजनम् अस्ति बहु करणीयम् अयि पिब पिब क्षीरम् किमेतत् किमासीत् किमेव मामये विनास्था किं नो अनाथान् कर्तुमिद्युत्येव नास्य वयम् अवकाशं दधीमहि कुशलिन एव स्म ऊष्मा तु किञ्चिदिव बाधते तदात्मानं गङ्गावारिणी क्षणं प्लावयामि इत्यागतः दीयतां सशाटी ललाटं लावण्यद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासादुभयमपि सम्भूय च मितः सुधालेपस्यूतिः परिणमति रागाहिमकरः तव स्तन्यमन्ये धरणिधर कन्ये हृदयतः
पयःपारावारः परिवहति सारस्वत इव दयावत्या दत्तम् द्रविडशिशुरास्वाद्यतरसा कवीना प्रौढानाम् अजनि कमनीयः कवयिता यद्येवं तूष्णीं निशिदता कथमुद्देशो न सफलो भवेत्। उत्तिष्ठता जाग्रता दिक्षु दिक्षु घुष्यतां वेदांत डिंडिमः। उपसंक्रम्य एतं आशैलादुदयात् तथास्तगिरितो भास्वत्यशो रश्मिभिर्व्याप्तं विश्वमनन्धकारमभवत् यस्य स्म शिष्यैरिदम् आराज्ञानगभस्तिभिः प्रतिहतश्चन्द्रायते भास्कर तस्मै शङ्करभानवे तनुमनो वाग्भिर्नमस्यात् सदा। शंकर उत्तुंग शृंगमारूढसि इतः परं क्व गन्तव्यमस्ति? नास्ति मे गन्तव्यम् अथापि गन्तव्यमितरेषां कृते। संसार दुःख तप्तानाम् अज्ञान हत चेतसाम् कामये सर्वलोकानां